दशमस्कन्धः अथ 53तमोऽध्यायः 53rd chapter श्लोका 1 श्रीशुक उवाच सत्सन्देशं निशम्य यदुनन्दनः पाणिना पाणिं प्रहसन्निदमब्रवीत् भगवानुवाच तथाहमपि तच्चित्तो निद्रां च न लभे निशि रुक्मिणा द्वेषात्मोद्वाहो निवारितः उन्मत्य राजन्यापसदान्विभे मत्परामनवद्याङ्गी मेधसोऽग्निशिखामिव उवाच हर्षं च विज्ञाय रुक्मिण्या मधुसूदनः युध्यतामाशु दारुकेत्याह सारथिम् सुग्रीवमेघ पुष्पबलाहकैः रथमुपानीय तस्थौ प्राञ्जलिरग्रतः स्यन्दनं शौरिः द्विजमारोप्य तूर्णकैः मानकानेकरात्रेण विदर्भानगमद्धैः आनन्दा
पुत्रस्नेहवशं गतः राजा कुन्तिनपतिः पुत्रस्नेहवशं गतः राजा कुन्तिनपतिः पुत्रस्नेहवशं गतः शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् राजा कुन्तिनपतिः पुत्रस्नेहवशं गतः शिशुपालाय स्वां कन्यां दास्यन् कर्माण्यकारयत् संसिक्तमार्गरत्या चतुष्पथम् पुरं संपृष्टसंसिक्तमार्गरत्या चतुष्पथम् पुरं संपृष्टसंसिक्तमार्गरत्या चतुष्पथम् ध्वजपताकाभिः तोरणैः समलङ्कृतम् चित्रध्वजपताकाभिः तोरणैः समलङ्कृतम् चित्रध्वजपताकाभिः तोरणैः समलङ्कृतम् पुरं संपृष्टसंसिक्तमार्गरत्या चतुष्पथम् चित्रध्वजपताकाभिः तोरणैः समलङ्कृतम् गन्धमाल्याभरणैः विरजोम्बरभूषितैः गन्धमाल्याभरणैः विरजोम्बरभूषितैः गन्धमाल्याभरणैः विरजोम्बरभूषितैः स्त्रीपुरुषैः श्रीमत् गृहैः अपूर्वूपितैः दृष्टं स्त्रीपुरुषैः श्रीमत् गृहैः दृष्टं स्त्रीपुरुषैः श्रीमत् गृहैः गन्धमाल्याभरणैः विरजोम्बरभूषितैः दृष्टं स्त्रीपुरुषैः श्रीमत् गृहैः देवान् समभ्यर्च्य विप्राश्च विधिवन्नृप देवान् समभ्यर्च्य विप्राश्च विधिवन्नृपा देवान् समभ्यर्च्य विप्राश्च विधिवन्नृपा देवीत्वा यथा न्यायं वाचयामास मङ्गलम् यथा न्यायं वाचयामास मङ्गलम् बोधयित्वा यथा न्यायं वाचयामास मङ्गलम् देवान् समभ्यर्च्य विप्राश्च विधिवन्नृपा बोधयित्वा यथा न्यायं वाचयामास मङ्गलम् स्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् स्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् सुस्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् उभयां शुकयुग्मेन भूषितां भूषणोत्तमैः आदां शुकयुग्मेन भूषितां भूषणोत्तमैः आदां शुकयुग्मेन भूषितां भूषणोत्तमैः स्नातां सुदतीं कन्यां कृतकौतुकमङ्गलाम् आदां शुकयुग्मेन भूषितां भूषणोत्तमैः सामर्ग्यजुर्मन्त्रैः वद्वा रक्षान्तिजोत्तमाः सामर्ग्यजुर्मन्त्रैः वद्वा रक्षान्तिजोत्तमाः चतुस्सामर्ग्यजुर्मन्त्रैः वद्वा रक्षान्तिजोत्तमाः वैजुगावग्रहशान्तये चक्रसामर्ग्यजुर्मन्त्रैः वद्वा रक्षान्तिजोत्तमाः पुरोहितो अथर्वविदे वैजुगावग्रहशान्तये हिरण्यरूपी अवासांसि तिलांश्च गुडमिस्थितान् हिरण्यरूपे अवासांसि तिलांश्च गुडमिस्थितान् हिरण्यरूपे अवासांसि तिलांश्च
च गुणविश्रितान् नादादेनूंश्च विप्रेभ्यो राजा विधिविदाम्बरः राजाधेनुश्च विप्रेभ्यो राजा विधिवदाम्बरः राजाधेनुश्च विप्रेभ्यो राजा विधिविदाम्बरः हिरण्यरूपे भवासां धीरांश्च गुणविश्रितान् राजाधेनुश्च विप्रेभ्यो राजा विधिविदाम्बरः एवं चेदिपति राजा दमघोषः सुताय वै एवं चेदिपति राजा दमघोषः सुताय वै एवं चेदिपति राजा दमघोषः सुताय वै कारयामास मन्त्रज्ञैः सर्वम् अभ्युदयोचितम् कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितम् कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितम् एवं चेदिपति राजा दमघोषः सुताय वै कारयामास मन्त्रज्ञैः सर्वमभ्युदयोचितम् मदच्युद्भिर्जानीकैर्यन्दनैर्हेममालिभिः सङ्कुलै सैन्यैः परीतः कुण्डिनं ययो विदर्भाधिपतिः समपेत्य अभिपूज्यत मे विदर्भाधिपतिः समपेत्य अभिपूज्यत तं मे विदर्भाधिपतिः समपेत्य अभिपूज्यत निवेशयामास मुदा कल्पितान्यनिवेशने निवेशयामास मुदा कल्पितान्यनिवेशने निवेशयामास मुदा कल्पितान्यनिवेशने तं मे विदर्भाधिपतिः समपेत्य अभिपूज्यत निवेशयामास मुदा कल्पितान्यनिवेशने प्रसादो जरासन्दः दन्तवक्त्रो विदूरतः तत्रशान्तो जरासन्धः दन्तवक्त्रो विदूरतः तत्रशान्तो जरासन्धः दन्तवक्त्रो विदूरतः राजकृश्चैत्यपक्षीया पौण्ड्रकाभ्यासहस्रशः आजन्मश्चैत्यवक्षीया पौण्ड्रकाभ्याः सहस्रशः आजन्मश्चैत्यवक्षीया पौण्ड्रकाभ्याः सहस्रशः तत्र शाल्वो जरासन्धः दन्तवक्त्रो विदूरतः आजन्मश्चैत्यवक्षीया पौण्ड्रकाभ्याः सहस्रशः रामद्विषो यत्ताः कन्यां सीद्याय साधितुम् कृष्णरामद्विषो यत्ताः कन्यां सीद्याय साधितुम् कृष्णरामद्विषो यत्ताः कन्यां सीद्याय साधितुम् यद्यागत्य हरे कृष्णः रामाद्यैर्यदुभिर्वृतः यद्यागत्य हरे कृष्णः रामाद्यैर्यदुभिर्वृतः यद्यागत्य हरे कृष्णः रामाद्यैर्यदुभिर्वृतः कृष्णरामद्विषो यत्ताः कन्यां चैत्याय साधितुम् यद्यागत्य हरे कृष्णः रामाद्यैर्यदुभिर्वृतः संगतास्तेन इति निश्चितमानसाः जग्मुर्भूभुजः सर्वे समग्रबलवाहनाः आजग्मुर्भूभुजः सर्वे समग्रबलवाहनाः आजग्मुर्भूभुजः सर्वे समग्रबलवाहनाः योत्स्यामः संहता
सर्वे समग्रबलवाहनाः भगवान् रामः विपक्षीयन् नृपोद्यमम् भगवान् रामः विपक्षीयन् नृपोद्यमम् भगवान् रामः विपक्षीयन् नृपोद्यमम् चैकं गतं हर्तुं कन्यां कलहशङ्कितः कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः भगवान् रामः विपक्षीयन् नृपोद्यमम् कृष्णं चैकं गतं हर्तुं कन्यां कलहशङ्कितः नमः श्रीहरये नमः श्रीहरये नमः जीवनस्मरणं